Om Sadashivasamarambham Shankaracharya Madhyamam Asmadacharya Paryantam Vande Guru Paramparam. Om Sahana Bhavatu Sahana Bhunaktu Sahaviryam Karvavahai Tejasvinavadhitamastu ma vidvishavahai. Om Shanti Shanti Shanti. Om Tat Sat. Om Namah Shivaya. Good morning, everybody. Good morning, Acharya. So, this is an occasion where we are gathered to pay respects to our colleague. It's a Shradhanjali to Sundar, who passed away last week. And all of you are familiar with him because he has been teaching for some time now. So, rather than dwell on any teaching, I thought I would share some aspects which would help you to appreciate him as a person. And I am, in a position to do so because I was in Ahmedabad and I had very frequent interactions with him, met up with him very frequently. So I'll start with a small story, which I think the teachers in this group may remember. About 3 years ago, we were discussing the way forward, because how the number of Bhagavad Gita teaching groups can be expanded. At that point of time, only I was teaching and maybe Shivani was teaching. So we thought we would include some more of the teachers and have more classes so that the teaching is available to more people. And I, drew out a list of people saying that these people should be considered for teaching in future. Among them also was Sundar. Veda was there, Tanmayi was there, and Sundar was there also. And after putting up this list, I was reminded of a small story. The story is that it's about Yudhishthir. So after the war was over, Yudhishthir called for a meeting. And he made an announcement in the square saying that, in the town square, saying that we will hold a meeting, 1 month from today. So the moment he said that, Bhimsen fell down laughing. He laughed and laughed and laughed and laughed. So everybody asked him, Arey, why are you laughing? Your elder brother, who is the king, has been saying that he'll call for a meeting. So what is there to laugh about? So Bhimsen said he is talking about 1 month hence. Apparently, he has met Lord Yama and Lord Yama has told him that, okay, I won't take you for 1 month. So he is able to see the future. So after this story was recounted in the group, Sundar had come to my house and he said, I really like the story. I think it relates to me also. So in retrospect, how prophetic that was, He started Gita, of course, but the Lord didn't let him finish it. And I'll give you a little bit of background about him so that we can all appreciate what kind of a person he was. I came into contact with him maybe something like 11 years or 10, 11 years ago in the TTC at Naya Dam. He was my TTC student. So he finished at TTC and, as he left. And I didn't really see him for a long time after that because those days I was in Kerala. As life would have it, we shifted to Ahmedabad
maybe 2017 or so. And Sundar came to know, I still don't know how he came to know, but he came to know that I was in Ahmedabad. Then he promptly contacted me. And of course, we got to talking and what we were doing. And then those days I was conducting the classes, of course. So Sundar said he also wanted the long-term study, and he joined up for the Gita study. In addition, we did quite a few things together in the first few years. We ran some yoga classes. We had a little bit of Shastric discourses where he gathered a lot of students. Then we started some activity of teaching the YCB students. And Sundar had a plan to expand his, this activity into a full-fledged center, because we had quite a few people here. Like we had Tanmay was here, Sundar was here, Pragya was here. So some 4-5 teachers were available, and we were even thinking in terms of a small little center. But at that point of time, COVID came. COVID put a stop to all this. So during the 3 years of COVID, Sundar studied, and he was one of the most serious and committed people I have seen. He quickly assimilated, and not only that, he taught the Yoga Sutras. And while teaching the Yoga Sutras, he would ask me, can I teach it from a non-dualistic point of view, from an Advaita point of view? So as you know, Yoga Sutras are mostly dualistic, but Sundar managed to teach that from an Advaitic point of view. And then he moved out into Tattva Bodha, and then even recently started a Gita session also. So sometime last year, I think it was March or something, when I was coming back from my TTC, April, when I came back from my TTC, I attended his daughter's wedding. It was a very happy occasion. And after that, a few days later, he asked me to come home, which was a very unusual request, because normally, he would always make it a point to come to my house. To ask me to come home, it's a very unusual request. Anyway, I went. So he was sitting there, and yeah, he told me that he had been diagnosed with pancreatic cancer, and he had surgery scheduled the very next day. I think that was in May of last year. So he went for the surgery, and the day after the surgery, I visited him. I was expecting to find what a person who is lying down in bed, covered up with needles all into him. But no, our Sundar was sitting up in bed and reading a book on Vedanta. This is the second day after the surgery. So while I was with him, the treating doctor came. There was a look of surprise on his face. So he said, what are you doing sitting up? You are supposed to have had the most major surgery that anybody can have had. But this guy, he was not disturbed. This is the first sign of transformation that we can see, what Shastra, what Vedanta brings into your life. Absolute peace in your mind. After that, of course, he went through several months of chemotherapy. And again in December, there was an unusual request. He said, I am going to see the doctor. I had just come back from TTC. So he said, I'm going to see the doctor for a post-chemotherapy checkup. Would you mind coming along? So I went with him. And, in retrospect, why would he say that? Right? So it looks like he had a premonition of what was to come. And they do say the future sometimes casts a finger on the present. So perhaps he even knew. Anyway, so we went for the checkup, and the doctor seemed quite distracted. I mean, he didn't really do much. He shuffled the papers around. All that somebody does when he's very uncomfortable, the doctor was doing. Then he put all the papers down and said, okay, Mr. Sundar, and I have seen you over the past few months, and I know you're very strong. So there is only one way that I can give the news. I better say it that way. So he said, you have only a few months to live. The therapy has not worked. So you put your affairs in order.
And literally, this is what he said, like bursting a bomb in somebody's face. He could have done it more gently, but I suppose he thought this was the only way. So, in the Ramayana, Valmiki writes a line that on one day, Sri Ram was told that tomorrow you will be made the king. Coronation was happening. On the other day, Ram was told that, you go to the forest for 14 years. And Valmiki writes a beautiful line. He says that there was no change in the facial expression of Sri Ram either of the days. Exactly what was Sundar's face when this was delivered. It was basically a death warrant, right? It was delivered. So he didn't, show too much emotion. He nodded his head. In fact, one can recall the famous word from chapter 2. Dukheshvanu vignamanaha sukheshu vigataspraha vitaraga bhayakrodaha titadhirmuniruchyate. Krishna could possibly have been describing Sundar of that day only. What did he do in the rest of his days? He spent very practically putting his things in order. He made his will. Everything that requires to be done to avoid inconvenience to those who are left behind. And then he wanted to spend the rest of his days in Shivananda Ashram, which he was fond of referring to as his second home. And of course, Shivananda Ashram with Prahladji and Natarajji, they welcomed him with open arms. His wish was fulfilled. And in early Jan of this year, or late Jan of this year, he shifted to Shivananda Ashram. He had also started some Ayurvedic therapy. And seeing his outlook, his cheerful outlook, we thought that, the Ayurvedic therapy would do some good, his health would turn around, but that was, of course, not to be. And he had told me once that the problem with the cancer which he had, the pancreatic cancer, was what? It leads to a very lingering, painful death. And he said, I don't want to spend my last days in an ICU with hundreds of needles sticking around me. Right? He was not afraid of death. It's only a preference. I would prefer a painless death rather than, lingering one. And of course, the Lord listened to his prayer. His death was quick, swift, painless, cardiac arrest. For us, he has been a source of great inspiration, clearly demonstrating that the study of the Shastra can toughen your mind to such an extent that even death will not disturb it. And I think he represents the very content of the Gita verse. Najayate mriyate va kadachit nayam bhutva bhavita va na bhoyaha ajo nitya shashvatoyam puranaha nahanyate hanyamane sharire. That was our Sundar. So in honor of Sundar, we will chant 3 chapters today. The first one by Tanmay, the second one by me, and the third one by Shivan. Tanmay ji, can you go ahead? So it will be a call and response. I suggest that all of you all can unmute and together with us or following us, you can chant. Tanmay, please go ahead. Om Acharya. So you can unmute yourselves if you'd like to all be a part of the chanting as well. Om Shri Paramatmane Namaha. Om Shri Paramatmane Namaha. Atha Dvadashodhyayah. Bhakti Yogaha. Arjuna Uvacha. Evam Satata Yuktaye
भक्तास्त्वां पर्युपासते एवं एवं सततयुक्ताये सततयुक्ताये भक्तास्त्वां त्वां पर्युपासते पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः ये ये चाप्यक्षरमव्यक्तं चाप्यक्षरमव्यक्तं येषां के तेषां योगवित्तमाः। योगवित्तमाः श्रीभगवानुवाच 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 मय्यावेश्य मनो ये माम् नित्ययुक्ता उपासते मय्यावेश्य मनो ये मय्यावेश्य माम् युक्ता उपासते नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमामताः श्रद्धया श्रद्धया परयोपेताः परयोपिताः ये ते मे युक्ततमाः। युक्ततमाः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते ये ये त्वक्षरमनिर्देश्यम् त्वक्षरमनिर्देश्यम् अव्यक्तं अव्यक्तं पर्युपासते उपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सर्वत्र सर्वत्र गमचिन्त्यं च गमचिन्त्यं च कूटस्थमचलं कूटस्थमचलं ध्रुवम् ध्रुवम् सन्नियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः सन्नियम्येन्द्रियं सन्नियेन्द्रियग्रामं ग्रामं सर्वत्र सर्वत्र समबुद्धयः समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः ते ते प्राप्नुवन्ति प्राप्नुवन्ति मामेव मामेव सर्वभूतहिते सर्वभूतहिते रताः रताः तेषोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् क्लेशोऽधिकतरस्तेषाम् तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते अव्यक्ता हि अव्यक्तायगतिर्दुःखम् गतिर्दुःखम् देहवद्भिरवाप्यते देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः ये तु ये तु सर्वाणि कर्माणि मयि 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 सन्न्यस्य मत्पराः सन्न्यस्मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते अनन्येनैव अनन्येनैव योगेन योगेन मां मां ध्यायन्त ध्यायन्त उपासते उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् तेषामहं तेषामहं समुद्धर्ता समुद्धर्ता मृत्युसंसारसागरात् मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् भवामि भवामि न न चिरात् चिरात् मया मय्यावेशितचेतसाम् वेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय मय्येव मय्येव मनमाधत्स्व मनाधत्स्व मयि बुद्धिं निवेशय निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः निवशिष्यसि निवसिष्यसि मय्येव अत ऊर्ध्वन्न ऊर्ध्वन्न संशयः संशयः
अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अथ अथ चित्तं चित्तं समादातुं न न शक्नोषि शक्नोषि मयि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासयोगेन ततः मामिच्छामि त्वं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव अभ्यासेऽप्यसमर्थोऽसि कर्म मत्कर्म परमो परमो भव भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि मदर्थमपि कर्माणि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानौ विशिष्यते श्रेयो हि ज्ञानाभ्यासात् ज्ञानाध्यानं विशिष्यते विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च अद्वेष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी निर्ममो निरहङ्कारः समुद्भक्तमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः हर्षामर्षभयोद्वेगैः यश्च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः अनपेक्षशुचिर्दक्षः उदासीनो उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः
यो न हृष्यति न त्वेष्टि न शोचति न काङ्क्षति यो यो न न हृष्यति न हृष्यति न द्वेष्टि द्वेष्टि न शोचति न शोचति न काङ्क्षति काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् यः स मे प्रियः शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समः शत्रौ च मित्रे च तथा मानावमानयोः समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो सन्तुष्टो येन केनचित् केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः अनिकेतस्थिरमति भक्तिमान् मे भक्तिमान् प्रियो प्रियो नरः नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते ये तु धर्म्यामृतमिदं ज्ञामृतमिदं यथोक्तं पर्युपासते पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः श्रद्धानामत्परमा भक्तस्तेऽतीव मे मे प्रियः प्रिया तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ॐ ॐ तत्सत् तत्सदिति श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासूपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे योगशास्त्रे भक्तियोगो नाम द्वादशोऽध्यायः भक्तियोगो नाम द्वादशोऽध्यायः अथ त्रयोदशोऽध्यायः अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः क्षेत्रक्षेत्रज्ञविभागयोगः क्षेत्रक्षेत्रज्ञविभागयोगो अर्जुन उवाच अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमिव च एतत् वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव श्रीभगवाच श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः
क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रज्ञं चापि क्षेत्रज्ञं मां मां विद्धि विद्धि सर्वक्षेत्रेषु सर्वक्षेत्रेषु भारत। भारत। क्षेत्रक्षेत्रज्ञोर्ज्ञानं यत्तज्ज्ञानं मतं मम। क्षेत्रक्षेत्रज्ञयो ज्ञानं क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं यज्ञानं मतं मतं मम। मम। तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत्। क्षेत्रं तत्क्षेत्रं यच्च यच्च यादृक् च यादृश यद्विकारि यतश्च स च यो यत्प्रभावश्च तत्समासेन मे शृणु। स स च च यो यो न यत्प्रभावश्च यत्प्रभावश्च तत्समासेन तत्समासेन मे मे शृणु। शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक्। ऋषिभिर्बहुधा ऋषिभिर्बहुधा गीतं गीतं छन्दोभिर्विविधैः छन्दोभिर्विविधैः पृथक्। पृथक्। ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। ब्रह्मसूत्रपदैश्चैव ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। हेतुमद्विनिश्चितैः। महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च। महाभूतान्यहङ्कारः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव बुद्धिरव्यक्तमेव च। च। इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः। इन्द्रियाणि इन्द्रियाणि दशैकं च दशैकं पञ्चेन्द्रियगोचराः। पञ्चेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। इच्छा द्वेषः सुखं इच्छाद्वेषसुखं दुःखं दुःखं सङ्घातश्चेतना सङ्गातश्चेतना धृतिः। धृतिः। एतत् क्षेत्रं समासेन सविकारम् उदारतम्। एतत्क्षेत्रं एतत्क्षेत्रं समासेन समासेन विकारमुदाहृतम्। कविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसाक्षान्तिरार्जवम्। अमानित्वमदम्भित्वम् अमानित्वमदम्भित्वम् अहिंसा अहिंसा क्षान्तिरार्जवम्। आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः। आचार्योपासनं शौचं आचार्योपासनं स्थैर्यमात्मविनिग्रहः। संयमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च। इन्द्रियार्थेषु वैराग्यम् अनहङ्कारेव च। जन्म मृत्युजरा व्याधिः दुःखदोषानुदर्शनम्। जन्म जन्म मृत्युजरा मृत्युजराव्याधिः व्याधिः दुःखदोषानुदर्शनम्। दुःखदोषानुदर्शनम्। असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु। असक्तिरनभिष्वङ्गः असक्तिर्निर्भङ्गः पुत्रदारगृहादिषु। पुत्रदारगृहादिषु। नित्यं च समचित्तत्वम् इष्ठानिष्ठोपपत्तिषु। नित्यं च नित्यं च समचित्तत्वम् समचित्तत्वम् इष्टानिष्टोपपत्तिषु। इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी। मयि मयि चानन्ययोगेन योगेन भक्तिरव्यभिचारिणी। भक्तिरव्यभिचारिणी। विविक्तदेशसेवित्वम् अरतिर्जनसंसदि। विविक्तदेशसेवित्वम् विविक्तदेशसेवित्वम् अरतिर्जनसंसदि। रतिर्जनसंसदि। अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम्।
अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा एतज्ज्ञानमिति प्रोक्तम् अज्ञानम् यदतोऽन्यथा ज्ञेयं यत् प्रवक्ष्यामि यज्ज्ञात्वामृतमश्नुते ज्ञेयं यत् वक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्सन्नादुच्यते अनादिमत्परं ब्रह्म न सत्तनासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः पाणिपादं सर्वतोक्षिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वम् आवृत्य तिष्ठति सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च असक्तं सर्वभृश्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत् सूक्ष्मत्वात् विज्ञेयम् दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितम् अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भक्त विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यदानादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि कारांश गुणांश्चैव विद्धिः प्रकृतिसम्भवान् विकारांश गुणांश्चैव विद्धिर्प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते
पुरुषः सुखदुःखानां सुखदुःखानां भोक्तृ भोक्तृत्वे हेतुरुच्यते हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्गते प्रकृतिजान् गुणान् पुरुषः पुरुषः प्रकृतिस्थो हि प्रकृतिस्थितो भुङ्क्ते प्रकृतिजान् जानन् गुणान् गुणा कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु कारणं कारणं गुणसङ्गोऽस्य सद्यो तदसद्योनिजन्मसु निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः उपद्रष्टानुमन्ता च उपद्रष्टानुमन्ता भर्ता भर्ता भोक्ता भोक्ता महेश्वरः महेश्वरः परमात्मेति चायुक्तः देहेऽस्मिन् पुरुषः परः परमात्मेति परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह एवं एवं वेत्ति वेत्ति पुरुषं पुरुषं प्रकृतिं च गुणैः सह प्रकृतिः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वथा सर्वथा वर्तमानोऽपि वर्तमानोऽपि न च भूयोऽभिजायते भूयोऽभिजायते ज्ञानेन आत्मनि पश्यन्ति केचित् आत्मानमात्मना ज्ञानेनात्मनि पश्यन्ति पश्यति केचिदात्मानमात्मना केचिदात्मनात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये साङ्गेन अन्येन योगेन कर्मयोगेन कर्मयोगेन चापरे चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्यभ्यः उपासते अन्ये त्वेवमजानन्तः जानन्तः श्रुत्वा अन्येभ्य तेभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः तेऽपि चातितरन्त्येव चातितरन्त्येव श्रुतिपरायणाः श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् यावत् सञ्जायते सञ्जायते किञ्चित् किञ्चित् तत्त्वं तत्त्वं स्थावरजङ्गमम् स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ क्षेत्रक्षेत्रज्ञसंयोगात् क्षेत्रक्षेत्रज्ञसंयोगात् विद्धि भरतर्षभ भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् समं सर्वेषु सर्वेषु भूतेषु भूतेषु तिष्ठन्तं परमेश्वरम् तिष्ठन्तम् विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति विनश्यत्स्व विनश्यन्तं यः यः पश्यति स पश्यति पश्यति समं पश्यन् हि सर्वत्र समवस्थितम् ईश्वरम् समं पश्यति सर्वत्र समवस्थितमीश्वरम् न हिनस्त्यात्मनात्मानं ततो याति परां गतिम् हीनस्त्यात्मनात्मानं ततो याति परां गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः प्रकृत्यैव च कर्माणि क्रियमाणानि प्राणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यः पश्यति तथात्मानं कर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति यदा भूतपृथग्भावम् भूतपृथग्भावम् एकस्थमनुपश्यति एकस्थमनुपश्यति
त एव च विस्तारं ब्रह्म सम्पद्यते तदा। तथैव च विस्तारं विस्तारं ब्रह्म ब्रह्म सम्पद्ये तदा। तदा। अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः। अनादित्वात् गुणत्वात् परमात्मायमव्ययः। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। शरीरस्थोऽपि शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते। यथा सर्वगतं सर्वगं सौक्ष्म्यात् सौक्ष्म्यात् आकाशं आकाशं निपलिप्यते। निपलिप्यते। सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। सर्वत्रावस्थितो सर्वत्रावस्थितो देहे देहे तथात्मानोपलिप्यते। यथा प्रकाशयत् एकः कृत्स्नं लोकम् इमं रविः। यथा प्रकाशयत्येकः प्रकाशयत्येकः कृत्स्नं लोकम् लोकमिमं रविः। क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। क्षेत्रं क्षेत्री तथा यथा कृत्स्नं प्रकाशयति भारत। क्षेत्रक्षेत्रज्ञोरेवम् अन्तरं ज्ञानचक्षुषाः। क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरज्ञानचक्षुषु। भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रविभागयोगो नाम त्रयोदशोऽध्यायः। अथ पञ्चदशोऽध्यायः। ॐ यतो पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। पुरुषोत्तमयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्त्वं वेद स वेदवित्। छन्दांसि यस्य पर्णानि वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः। अधश्चोर्ध्वं प्रसृताः गुणप्रवृद्धविषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते
नान्तो न चार्दिन च सम्प्रतिष्ठा रूपमस्येह ततो यत्पुनः चादीर्ण न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा अश्वत्थमेनं सुविरूढमूलम् सङ्गशस्त्रेण दृढेन ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी एव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिरसता पुराणी निर्मानमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययम् न तत् द्वन्द्वैर्विमुक्ताः पदमव्ययन्त न तद्भासयते सूर्यः न शशाङ्को न पावकः न तद्भासयते सूर्यो शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति मनश्चेन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितम् विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः
यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तो योगिनश्चैनं पश्यत्यात्मनवस्थितम् यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यतन्तो प्रकृतात्मानो नैनं पश्यन्तचेतसः यदादित्यगतं तेजः यद्भासयतेऽखिलम् यदादित्यगतं तेजो यद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् यच्चन्द्रमसि यच्चाग्नो विद्धि मामकम् कामाविश्य च भूतानि धारयाम्यहमोजसा कामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः पुष्पामि चौषधीः भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पञ्चाम्यन्नं चतुर्विधम् प्राणापानसमायुक्तः चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टः मतः स्मृतिर्ज्ञानमपोहनं च सर्वस्य चाहं हृदि सन्निविष्टः मतः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् वेदैश्च सर्वैरहमेव वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च द्वाविमौ पुरुषै लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवम् असम्मूढः जानाति पुरुषोत्तमम्
यो यो मामेवम् जानाति जानाति पुरुषोत्तमम् सर्वविद् भजति माम् सर्वभावेन भारत सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमानः स्यात् कृतकृत्यश्च भारत एतद्बुद्ध्वा बुद्धिमानः भारत ॐ तत्सत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः Om Tat Sat, Om Namah Shivaya. Om Tat Sat. Thank you all for your participation. Thank you. Om Om. पूर्णमदम् आचार्य जी we'll do पूर्णमद पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णमादाय पूर्णमेवावशिष्यते शान्ति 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 शान्तिः हरिः श्रीगुरुभ्यो नमः हरिः ओम् हरिः ओम् हरिः ओम तत्सत्।